सीतापते राम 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 राम। श्री राम नाम संकीर्तन की जय। सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्र परब्रह्मणे नमः। प्रहलाद नारद पराशर पुंडरीक व्यास अम्बरीश शुभ शौनक भीष्मदाल्प्यान् रुक्मांगद अर्जुन वसिष्ठ विभीषणादीन् पुण्यानिमान् परम बाहुदान् स्मरामि। शुक्लं वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वाहि सत्यः सुमनसः सर्वार्थानाम् उपक्रमे यं नत्वा गतकृत्यः स्योः तं नमामि गजाननं। दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिम् अयिमक्षमालां तदान हस्ते नैकेन बत्वं सितमविश्य सुखं पुस्तकं चावरेण भाषा गुन्तेन्तु शङ्खस्फटिकमणिनिभा पासमान असमान सामे वाक्तेव देयं निवसतु वदने सर्वदा सुप्रसन्न। पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकि कोकिलं। वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं पौणयादि पराङ्गतिं यः पिबन् रामचरितामृतसागरम् अतृप्तस्थं मुनिं वन्दे। राचेतसमहल्मषं कोष्पतिकृतवाराशिं मशकीकृतराक्षसं रामायण महामाल रत्नं वन्दे अनिलात्मजम्। अंचनानन्तनं वीरं जानकी शोकनाशनं कविशमक्षहन्तारं वन्दे लङ्का भयङ्करम्। उल्लङ्घ्य सिन्धो सलिलं सलीलं यत्सोहभक्तिं जनकात्मजायाः आदाय देनैव तदाहलङ्गां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमधिपाडलाननं काञ्चनात्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि भवमाननन्तनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकञ्चलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं। मनोजवं मारुते तुल्यवेगं जितेन्द्रियं बुद्धिमदां वरिष्ठं वादात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीरामदूतं शिरसा नमामि। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। यः कर्णाञ्जलि सम्बुडैरहर अहर सम्यक् पिबत्यादरात् वाल्मीकिर्वदनारविन्दकलितं। रामायणाख्यं मधु जन्म व्याधि जरा विपत्ति मरणैः स अत्यन्त स उपद्रवं संसारं स विहाय कच्छति पुमान्। विष्णोः पदं शाश्वतं तदुपगत समास सन्धियोहं सममधुरपदार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं। दशशिरसश्च वदं निशामयत्वं वाल्मीकिगिरिसम्भूता रामसागरकामिनी। पुनादु भुवनं पुण्या रामायण महानदी श्लोकसार समाकीर्णं सर्गकल्लोलसङ्कुलं गाण्डक्राह महामीनं वन्दे रामायणार्णवं। वेदवेद्य परे पुंसि जादे दशरथात्मजे वेदः प्राचेदसा दासीत् साक्षात् रामायणात्मना। वैदेही सहितं सुरत्रमदले हैमे महामण्डपे वैदेही सहितं सुरत्रमदले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम्। अग्रे वाचयति प्रपञ्चन सुदे तत्त्वं मुनिभ्यः परं व्याख्यान्तं वरदादिभिः परिवृतं। रामं भजे श्यामलं वामे भूमि सुधा परश्च हनुमान् पश्चात् सुमित्रा सुतः। शत्रुघ्नभरतश्च पार्श्वतलयोर्वायवादिकोणेषु च सुग्रीवश्च विभीषणश्च युवरात् तारौ सुतौ जाम्बवान्। मध्यनीलसरोज कोमलरुचिं रामं भजे श्यामलं। नमोस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोस्तु रुद्रेन्द्र यमानिलेभ्यो नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षावहं सीता अन्वेषण तत्परं कविवरं कोडिन्तु सूर्यप्रभं। लङ्काद्वीपभयङ्करं सकलतं सुग्रीवसम्मानितं।
देवेन्द्रादि समस्त देवविनुतं काकुत्स्थं तोदं भजे। जय जानकी अंतस्मरणं जय जय राम राम. ஸ்ரீயப்ப தியான சீதாராமனுடைய பூர்ண அனுகிரக விசேஷத்தினால் நடந்து வரக்கூடிய ஸ்ரீமத் வால்மீகி ராமாயணம் மூலபாராயணத்தில் இப்போ மூலபாராயணம் வந்து 60 ஜடாய சம்ஸ்காரம் பார்த்துட்டோம். ஜடாய மோட்சம் இதோட நம்ம போன பகுதியில் பூர்த்தி பண்ணியிருக்கோம். 68வது சர்க்கம் வரையும் பூர்த்தி பண்ணியிருக்கோம். இப்போ 69வது சர்க்கம் நம்ம பாராயணம் பண்ணணும். 69வது சர்க்கம் இப்போ பாராயணம் பண்ணலாம். ஏகோண சப்ததிதம சர்க்கः கபந்தக்ராஹः कृत्यैवं उदकं तस्मै प्रस्थितो रामलक्ष्मणौ अवेक्षन्तु वने सीतां पश्चिमं जग्मदोद्दिशं तौ दिशं दक्षिणां गत्वा शरचापासिदारिणौ अविप्रहदम् ऐष्बाहो पन्तान् प्रतिजग्पदः कुल्मवृक्षस्य बहुभिर्न लदाभिश्च प्रवेष्टितम् आवृतं सर्वतो दुःखं दहनं घोरदर्शनं व्यतिक्रम्यतु वेगेन गृहीत्वा दक्षिणां दिशं सुभीमं तन्महारण्यं व्यधियादो महाबलौ ततः परं जनस्थानात् त्रिक्रोशं गम्य राघवौ क्रौञ्चारण्यं विविशदं गहनं तौ महोजसौ नानामेघगणप्रख्यं प्रहष्टमिव सर्वतः नानावर्णैः शुभैः पुष्पैः मृगपक्षिगणैर्वृतं यदृक्षमाणो वैदेहीं तत्पणं तौ विचिक्यदुः तत्र अवतिष्ठन्तौ सीताहरणकर्षितौ ततः पूर्वेण तौ गत्वा त्रिघोषं दादरौ तदा क्रौञ्चारण्यम् अधिक्रम्य मदङ्गाश्रमम् अन्तरे दृष्ट्वा तु तत्पणं घोरं बहुभीमं बृहत्वजं नानासत्त्वसमाकीर्णं सर्वं गहनपादपं ततृषादे गिरौ तत्र तरिं दशरथात्मजौ पादालसमगम्भीरां तमसा नित्यसंवृताम् आसत्यतौ नरव्याक्रौ नर्यस्तस्य अभिदूरतः ततृषादे महारूपां राक्षसीं विकृतानां भयदाम् अल्पसत्त्वानां बीभत्सां रौद्रदर्शनां लम्बोदरीं दीक्षदंशां करालां वर्षत्वचं भक्षयन्ति मृगान् भीमान् विकटां मुक्तमोत्तजान् रक्षतां तौ ततस्तत्र भ्रातरौ रामलक्ष्मणौ सा समासात्यदौ वीरौ रुजन्तं भ्रातरकृतः ये हि रंस्या वहेत् त्यक्त्वा समालम्पद लक्ष्मणम् उवाच चैनं वचनं सौमित्रिम् उपगुह्य स अहं तु अयोमुखी नाम लाभस्ते त्वमसि प्रियः नादपर्वतगूढेषु नदीनां पुलिनेषु च आयुशेषमिमं वीरहत्वं मया सह संस्यसे एवमुक्तस्तु कुपितः गर्गमुत्सृत्य लक्ष्मणः कर्णनासस्तनं चास्यः निचगर्तारिसूतनः कर्णनासे निकृत्य तु विस्मरं सा विनत्यच्च यदा गदं प्रदुत्राव राक्षसीं भीमदर्शना तस्यां गदायां गहनं विशान्तौ वणमौजसा आसेदतुर् अमित्रक्नौ प्रादुरौ रामलक्ष्मणौ लक्ष्मणस्तु महातेजः सत्त्ववान् शीलवान् शुचिः अप्रवित्त प्राञ्जले वाक्यं प्रादरं तीर्थतेजसं स्पन्दते मे दृढं बाहुर् उत्पिक्तमिव मे मनः प्रायश्चाप्य अनिष्टानि निमित्तानि उपलक्ष्य ये तस्मात् सज्जिम् अभवार्यं तं गुरुष्व वचनं हिदं ममैव हि निमित्तानि हि सत्यसंसन्ति सम्प्रमम् एष वञ्चुलको नाम पक्षिः पर्वदारुणः आवयोर्विजयं युक्तेः संसन्निव विनत्ति तयोरन्वेषदादोर्येवं सर्वं तत्पणमोजसा सञ्जक्ते विपुलः सप्तः प्रपञ्चन्निव तत्पणं संवेष्टितम् इवात्यर्थं गगनमादर्स्पना पणस्य तस्य शब्दो अभूत् दिवम् आपूरयन्निव तं शब्दं काङ्क्षमाणस्तु रामकक्षे सहानुजः ततश्च महाकायं राक्षसं विपुलोरसं
ततस्तत्रः तावुपो प्रभुगे स्थितं विवृत्तम शिरोग्रीवं कवन्तम् ओदरे मुखं रोमभिर्निशितस्तीक्ष्णैर् महागिरिं विवोच्छ्रितं नीलमेघनिभं रौद्रं मेघस्तं निधनिस्पणम् अग्निज्वालानिकाशेन ललाटस्तेन दीप्यदा महापक्ष्मेन पिङ्गेन विपुलेनायुधेन च येगेन वरसे घोरेण नयनेन आशुदर्शिना महता दंशोपन्नं तं लेलिहानं महामुखं रक्षयन्त महाघोरान् दक्षसिंहमृगद्विपान् घोरो मृजोः विहिर्वाणाम् उभौ योजनमायुधौ पराभ्यां विविधान् गृह्य वृक्षान् पक्षिगणान् मृगान् आकर्षन्तं विकर्षन्तम् अनेकान् मृगयोधवान् सिद्धमावृत्य पन्तानं तयोर्भ्रातुः प्रपन्नयोः आदतः समभिक्रम्य स्वसमर्थः ततश्रतुः महान्तं दारुणं भीमं खबन्तं मृजुसंवृतं खबन्तमिव संस्थानात् अधिघोरप्रदर्शनं स महाबाहुरत्यत्तम प्रसाद्य विपुलौ भुजौ चक्रः सहितावेव सा राघवो पीडयन् बलात् कर्किणः दृढधन्वाणो दिक्पतेजो बभुर्धरौ प्रादरौ विवशं प्राप्तः दृश्यमाणो महाबलौ तत्र धैर्यणः सूरस्थः राघवो नैव विद्यते बाल्यात् अनाशयत्वाश्च लक्ष्मणस्तु अधिविद्यते उवाचश्च विषण्णः सन् राघवानुजः पश्य मां वीरविवशं राक्षसस्य वशं कथम् अयेगेनः विनिर्मुक्तः परिमुञ्चस्व राघव मां हि बोधबलिं तत्त्वः पलायस्व यदा सुखम् अधिगन्तासि वैदेहीम् अचिरेणेदि मे मदिः कदलप्यच्च काकुस्तः पितृवैदामहं महिं तत्र मम रामसाध्यस्त स्पर्तुमर्हसि सर्वदा लक्ष्मणेनैव मुक्तस्त रामः सौमित्रिमब्रवीत् मास्पत्रासम कृता वीर नहि त्वाट्टृक् विषीदति एतस्मिन् अन्तरे क्रूरः प्रादुरो रामलक्ष्मणौ अप्रच्छत् गणनिर्घोषः कवन्तो दानवोत्तमः कौ युवां ऋषभस्कन्धः महागड्गतरौ घोरं देशमिमं प्राप्तः दैवेन मम चाक्षुषौ अदृतं कार्यमिहत् किमर्थं साहुदौ इमं देशम् अनुप्राप्त क्षुधात्वस्यः तिष्ठतः बाणचापकल्कौ च दीक्ष्णशृङ्गविभौषवौ ममास्य मनु सम्प्राप्तो दुर्लभं जीवितं पुनः तस्य तत्पचनं श्रुत्वः कपन्तस्य दुरात्मनः उवाच लक्ष्मणं रामः मुखेन परिशिष्यदा पश्चात् कृच्छतरं प्राप्त्यः दारुणं सत्यविक्रम व्यसनं जीवितान्ताय प्राप्तमप्राप्य तां प्रियां कालस्य सुमहत्वीर्यं सर्वभूतेषु लक्ष्मण तां च मां च नरं व्याक्र व्यसने पश्य मोहितौ नादिवारो अस्ति दैवस्यः सर्वभूतेषु लक्ष्मण सूराश्च बलवन्तस्तः कृतास्त्रश्च कणाजिरे कालाभिपन्नः सीदन्ति यतः बालकसेतवः इति प्रवणः दृढसत्यविक्रमो महायशः दाशरथिः प्रतापवान् अवेक्ष सौमित्रिम् उदक्रपौरुषं स्थिरं तदा स्वां पदिमात्मनाकरोत् इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये षड्विंशतिसहस्रिकायां संहितायाम् अरण्यकाण्डे खबन्तक्राहो नाम एकोनसप्ततितमः सर्गः। श्री हरे नमः श्री हरे नमः श्री हरे नमः। जानीकान्तस्मरणं जय जय राम राम। एळुवदव सर्गं सप्ततितमः सर्गः। कबन्धबाहुच्छेदः। तौ तत्र स्थितौ दत्तः प्रातरौ रामलक्ष्मणौ बाहुपाशपरीक्षिप्तौ कबन्तौ वाक्यमब्रवीत् तिष्ठत किं न मां दृष्ट्वा क्षुधार्तं क्षत्रियशवौ आहारार्थं तु सन्तुष्टौ दैवेन गतचेतसौ तत्लक्ष्मणवाक्यं प्राप्तकालं हितं तदा उवाचात्मेन समापन्नो विक्रमे कृतनिश्चयः त्वां च मां च पुरा दुर्नम् आदत्ते राक्षसादमः तस्मादसिन्याम् अस्यासु
अश्याशु बाहु चिंतामहै गुरु भीषण अयं महाकाय राक्षसः भुजविक्रमः लोकं हदिचिदं कृत्वः ह्यावां हन्तमिहच्छति यच्चष्टानां पदराजन् कुत्सितः जगदीपदेः पदमत्योपनीतानां वसनामिव राघव एतत् सञ्जल्पितं श्रुत्वा द्वयोः कृतस्थराक्षसः विदार्यास्यं ततो रौद्रं द्वौ रक्षयितुम् आरभते ततस्तदेशकालक्ष्यं गत्याप्त्यां एव राघवो अत्यन्ततां सुसंस्पृष्टौ बाहु तस्यांशदेशतः दक्षिणं बाहुम् असक्तमसिना ततः चिच्चेद रामः वेगेन सव्यं वीरस्तु लक्ष्मणः स बबाध महाबाहो छिन्नबाहुर्महास्पणः कांच दिशश्चैव नादयञ्चलदौ यदा स निकृतः भुजौ दत्तः शोणितौ परिप्लुतः दीनपप्रच्छदौ वीरौ कौ युवां यदि दानवः यदि तस्य प्रवाणस्य लक्ष्मणः सुबलक्षणः सशंसराघवं तस्यः कबन्धस्य महाबलः अयमिक्ष्वाकुदायाधो राम नाम जनै श्रुतः अस्यैव अवरचं भित्तिः म्रादरं मां च लक्ष्मणं मात्रा प्रतिहते राज्ये राम प्रव्राजितोपणं मया सह सरत्येष बाध्यया च महत्पणम् अस्य देव प्रभावस्य वसतो द्विजने वने राक्षसा अपहृता बाध्यः यामिञ्चन्त विहागतौ त्वं तु को वा किमत्तं वः कवन्तसदृशो प्रणे आस्येन उरसि दीप्तेनः भक्तजङ्को विचेष्टसे एवमुक्तकवन्तस्थः लक्ष्मणेन उत्तरं वचः परमवेदस्थ तदिन्द्रवचनं स्मरन् स्वागतं त्वां नरव्यक्षः दृष्ट्यः पश्यामि वामहं दृष्ट्या क्षेमः निकृत्तमेः युवाप्त्यां बाहुपन्तनौ विरूपं यश्च मे रूपं प्राप्तं अभिनयात् यदा तन्मे शृणु नरव्यक्ष तत्पद संसदस्तव इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे खवन्तबाहुच्छेदो नाम सप्ततितमः सर्गः। श्री हरे नमः शरणं शरणं जानीकान्तस्मरणं जय जय राम राम। एकसप्ततितमः सर्गः खवन्तसावाख्यानं। पुरा राम महाबाहो महाबलपराक्रमः महाबलपराक्रमं रूपमासीन महाचिन्त्यं विश्वलोकेषु विश्रुतं यदा सूर्यस्य सोमस्य शक्रस्य च यदा बुभुः स अहं रूपमिदं हत्वः लोकवित्रासनं महत् ऋषिन्वणहदान् रामः प्रासयामि ततस्ततः अधस्तोलशिरास रामः महर्षिकोविदोर्मया सचिन्वन् विविधं वन्द्यः रूपेण अनेन दर्शितः तेनाहमुक्त प्रेक्ष्यैवं घोरसापम् अभिदायिना ये देवे दशंसंस्थेः रूपमस्तु विकर्षितं समयः याचितकृतः सापस्यां तु भवेदिति अभिशापकृतस्यर्हि तेनेदं भाषितं वचः यदा चित्तः भुजो रामस्त्वां दहेत् विजने वने तदा त्वं प्राप्स्यसे रूपं समेवः विपुलं शुभं श्रिया विराजितं वत्तं धनस्त्वं वेत्ति लक्ष्मण इन्द्रकोपादितं रूपं प्राप्तमेव जनाजिरे अहं हि तव सौक्रेणः पितामहम् अदोषयत् दीर्घमायुः सर्वे तदोम्यं विप्रमो अस्पृशत् दीर्घमायुः मया प्राप्तं किं मे शक्रः परिष्यति इत्येवं वृत्तिमाप्य आस्ताय रणे शक्रम् अदर्शयन् तस्यः बाहुप्रमुक्तेन वज्रेण सदपर्वणा शक्तिनि चैव मूर्ता च शरीरे सम्प्रवेशितं समयः याच्यमानः सन्नानयत्यम् असाधनं पितामहवच सत्यं ततस्थिति मम प्रवृत्ते अनाहारः कथं शक्तः भक्तशक्तिशिरोमुखः वज्रेण अभिहरकालः सन्दीप्यमपि जीवितम् एवं तस्तमे शक्तो बाहु योजनमायदौ तादस्यं च मे मुक्षुः दीक्षादंष्ट्रम् अकल्पयत् स अहं भुजाप्यां दीर्घाप्यां संक्षिप्त्यास्मिन् गणेशरान् श्रीमत्पिबं ऋषभव्याघ्रान् वक्ष्यामि समन्ततः सद्भो माम अब्रवीत् इन्द्रो यदा रामः स लक्ष्मणः चेत्स्यदे समरे बाहु तदा स्वर्गं गमिष्यसि अनेन वपुषा रामः वने अस्मिन् राजसत्तम यत् पश्यामि सर्वस्य ग्रहणं साधु रोचये अवश्यं ग्रहणं रामः मन्ये अहं
समुपैष्यति इमां पत्यं पुरस्कृत्य देहन्यासकृतश्रमः सत्त्वराम असिपत्तन्तेः नाहमन्येन राघव शक्यो हन्तम् यदा तत्त्वम् एवमुक्तं महर्षिणा अहं हि मदिसाचिव्यं करिष्यामि नरश्रव मित्रं शैवो उपदेक्ष्यामि हे सुगाप्यहं संस्कृतास्मिना एवमुक्तस्तु धर्मात्मः करुणाब्धेन राघव इदं जगादवचनं लक्ष्मणस्य उपशृण्वतः रावणेन कृताबाध्यः मम सीता यशस्विनी दृष्टान्तस्य जनस्थानात् सह प्रातः यदा सुगं नाममात्रं तु जानामि न रूपं तस्य रक्षसः निवासं वः प्रभावं वा वयं तस्यन्न विद्महे स्वगातानाम् अनादानम् एवं विपरीतावतां कारुण्यं सदृशं कर्तुम् उपकारेण वर्ततां काष्ठानि यादयः शुष्कानि हि काले भक्तानि कुञ्जरैः रक्ष्यामस्त्वां वयं वीरस्वप्ने महति कल्पिते सत्त्वं सीतां समाचक्षः येन वा यत्र वा हृदा गुरुकल्याणम् अत्यर्थं यदि जानासि तत्पदः एवमुक्तस्तरामेण वाक्यं धनुरनुत्तमं त्ववाच कुशलो वक्तं वक्तारमपि राघवं दिव्यमस्ति न मे ज्ञानं नाभिजानामि मैथिलीं यस्तं यास्यति तं वक्ष्ये दत्तं स्वं रूपमस्थितः अदत्तस्य तु विख्यातं शक्तिरस्ति तमे प्रभो राक्षसं तम महावीर्यं सीतायेन हृदा तव विज्ञानं हि मम पृष्ठं सावदोषेण राघव स्वकृतेन मया प्राप्तं रूपं लोकविगर्हितं किं तु यावन्न यात्यस्तं सविता श्रान्तवाहनः तावन् वडे श्रित्वा दहमा राम यदा विधि रक्तस्त्वयाहम् अवडे न्यायेन रघुनन्दन रक्ष्यामि तमहं वीरयस्तम न्यास्यति राक्षसं ध्यान सत्यं च कर्तव्यं न्यायवृत्तेन राघव कल्पयिष्यति ते प्रैतः साहाय्यं रघुविक्रमः न हि दस्यास्ताभिज्ञातं विष्णुलोकेश राघव सर्वान् परिश्रुतो लोकान् पुरासौ कारणान्तरे इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रकाव्ये संहितायाम् अरण्यकाण्डे कबन्धशापाख्यानं नाम एकसप्ततितमः सर्गः श्री हरे नमः श्री हरे नमः श्री हरे नमः जानिकान्तस्मरणं जय जय राम राम 72வது सर्गं श्री सप्ततितमः सर्गः सीता अधिगमो उपायः एवमुक्तो वीरः कवन्तेन नरेश्वरो गिरिप्रतरमासत्यः पावकं विसर्जदुः लक्ष्मणस्तु महोल्काभिः ज्वलिताभिः समन्ततः सीतामाधिपयामास सा प्रजज्बाल सर्वतः तच्छरीरं कवन्दस्य कृतपिण्डोपमं महत् मेधसा पच्यमानस्य मन्त्रं दहति पावकः स विदुयः चितामाशुः विदुमुः अग्निरिवोत्थितः अरजवाससि विप्रन्मालां दिव्यां महाबलः अधश्चिताय वेगेन भास्करः विमलाम्बरः पद्मपादासु संहृष्टः सर्वप्रत्यङ्गभूषणः विमाने भास्करे दृष्टन् हंसयुक्ते यशस्करे तवयच्च महातेजा दिशो दश विराजयन् स अन्तरिक्षगतः रामं कवन्तः वाक्यमब्रवीत् शृणु राघव तत्त्वेन यतः सीताम् अवाप्स्यसि रामशक्तियुक्तयोः लोके व्याभिः सर्वं विमृश्यते परिमृष्टो दशान्तेन दशाभागेन सेव्यते दशाभागकदो हीनस्तम हि रामः स लक्ष्मणः तत्कृते व्यसनं प्राप्तं त्वयः दारप्रदर्शनं तत्तपस्यं त्वया कार्यः स सुहृत् सुमताम्बर अकृत्वः हीनदेहे सिद्धिमहं पश्यामि चिन्तयन् श्रूयतां साम वक्ष्यामि सुग्रीवनामोणः तत्र विनस्तः कृत्येन वारिणा सक्रसूनुना दृश्यमुखे गिरिवरहे पम्बापर्यन्तं शोभिते निवसत्यात्मवान् वीरश्चतुर्भिः सह बाणभिः वानरयन्त्र महावीर्यस्तेजोवान् अमितप्रभः सत्यसन्धविनीतस्थः तिदिमान् मणिमान् महान् दक्षप्रकल्पः तिदिमान् महाबलपराक्रमः रात्र निवासितो रामः राज्यहेतुर्महाबलः सदैव सहायोगत्वं च सीतायाः परिमार्गणे भविष्यति हिते राम मा च शोके मणप्रदा कवितव्यं हि यच्चाभिः न तत्शक्यमिहां यदा कर्तुमिक्ष्वाकु सात्वरः कालो हि दुरतिक्रमः अर्चशिक्रमिदो रामसुग्रीवं तं महाबलं वयस्यं तु गुरुः क्षिप्तमिदो तत्पात्य राघव
अत्रोहाय समागम्यः दीप्यमानः विपावसु पचतेः नाममन्तव्यः सुग्रीवो वानरादिवः तदच्च कामरूपिच्छः सहायात्यं च वेद्यवान् शक्तत्यः युवां कर्तुं कार्यं तस्य चिकीर्षितं तदात्तो वा कृत्यमेव करिष्यति स रक्षरजसः पुत्रः पम्बामडिति शङ्कितः भास्करस्यादसः पुत्रः वालिना कृतकल्पिषः सन्निधाय आयुधं क्षिप्रं तस्य मुखालयं कविं पुरुराघव सत्यनः वयस्यम वनचारिणं सखिस्थानानि सर्वाणि कार्त्यानः कविकुञ्जरः नरमांसासिनां लोके नैपुण्यात् अधिगच्छति न तस्य विदितं लोके किञ्चिदस्ति हि राघव यावत् सद्य प्रदपतिः सहस्रांशु अरिन्तम स नदीन् विपुलान् शैलान् गिरिदुर्गाणि कन्दरान् अन्वेषमाणः सप्तमभक्तिः ते अधिगमिष्यति वानरश्च महाकायान् प्रेषयिष्यति राघव दिशो विषेदं तां सीतां तत्त्वयोगेन शोचतिं स ज्ञास्यति परावरोहं निर्मलं रावणालये समे स मेरुशृङ्गाग्रगदाम् अणिन्तितां तदस्य पादालतले अभिवाश्रितां प्लवङ्गमाणं प्रबलस्तवप्रियां निहत्य रक्षांसि पुनः प्रदास्यति इत्यर्थ श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रकाव्यं संहितायाम् आरण्यकाण्डे सीता अधिगमो उपायो नाम 370तमः सर्गः। श्री हरे नमः श्री नमः श्री नमः जानीकान्तस्मरण जय जय राम राम 370तमः सर्गः। ऋष्यमुख मार्गकथनं तर्शयित्वा रामायः सीतयः परिमार्गणे वाक्यम् अन्वर्थमर्थज्ञः कवन्तः पुनरब्रवीत् एष राम शिवपन्थः शैत्रैदेः पुष्पिताक्रमाः प्रदेशं दिशमाश्रित्य प्रकाशन्ते मनोरमाः जम्बुप्रियालबणसं क्रोधदिन्दुगाः अश्वतः कर्णिकारस्थः चूदाश्चान्ये च पादपाः तन्मणा नागपक्षस्थः तिलकः नक्तमालकाः नीलाशोकः कदम्बास्तः करवीराश्च पुष्पिताः अग्निमुख्यः अशोकास्थः सुरक्तः पारिपत्रकाः दानारुह्यातगवा भूमौ पादयित्वाच्युतान् बलात् अमृतकल्पाणिः भक्ष्यन्तौ गमिष्यतः तदातिक्रम्यः काकुत्स्थः वनमं पुष्पितपादपं नन्दनप्रतिमं नान्यत् कुरवः तत्तरा इव सर्वकामफलायत्तः पादवास्तुः मधुस्रवाः सर्वे च ऋतवस्तत्र वने चैत्रादेः यदः तदा बलभारा नदास्तत्रः महाविडवदारिणः शोभन्ते सर्वदस्तत्रः मेघपर्वतसन्निभाः दाणारुह्य आदवा ओमः पादयित्वा यदा सुगम् फलानि अमृतकल्पाणिः लक्ष्मणस्ते तदास्यतिः सङ्क्रमन्तः वरान् देशान् शैलान् शैलं वनात्मनं तदा पुष्करिणीमे वीरः पम्बां नाम भविष्यतः असर्कराम् अभिप्रंसो समतीर्थाम् असैवलां रामः सञ्जातबालूकां कमलोत्पलशालिनीं तत्र हंसः प्रभाक्रौंसः क्रूराश्चैव राघव बल्गुस्पणः निकुञ्चन्ति पम्बासलिलगोचराः त्वत्विजन्ते नदान् दृष्टः पदस्य अहोविदा पुरा पृथोपमान् स्वरांस्तान् त्रिजान् भक्षयिष्यतः स्वहितान् वक्रदण्डांश्च नडमीनांश्च राघव पम्बायां विषविर्मत्स्यां तत्र राम वरान् हतान् निरस्तपक्षान् तप्तान् कृशान् एककण्टकान् नवभक्त्यः समायुक्तः लक्ष्मणः सम्प्रतास्यति प्रसन्ते कादुः पक्ष्यान् पम्बायाः पुष्पसञ्चये अत्रकन्ते शिवं वारि स्वादशीतमणामयं पुत्रस्य सरदाकृष्टं रौप्यस्फटिकं सन्निपम् अथो पुष्करवर्णेन लक्ष्मणः पाययिष्यति स्थूलान् गिरिगुहाशय्यान् वानरान् वनचारिणः सायाक्ष्णेः विचरन् रामः दर्शयिष्यति लक्ष्मणः अवं लोभतुभावृत्तान् वृषभाणिव दत्ततः भगवान् विताश्च पम्बायाः रक्षसि त्वं नरोत्तमः सायाक्ष्णे विचरन् रामः विधवीम् आल्य दारिणः सीतोदकं च पम्बायाः दृष्ट्वा शोकं विधास्यसि स
सो मनोभिश्य शिरास्तप्रसादकरः नक्तमावगाः उत्पलाञ्च मृल्लाणिः पङ्कजानि च राघव नदानिः कश्चिन् माल्यानिः तत्रादोपि इदानरः अचवैः अचवैः लाणदां यान्ति न च सीर्यन्ति राघवः अत्यङ्गशिष्यास्तत्ता ऋषयः समाहितः तेषां वारावि प्राणं वन्यमाहरतां गुरौ ये प्रवेदुर्महिमगुणं शरीरात् स्वेदबिन्दवः तानि जानानि माल्यानि मुनिनाम तपसा तदा स्वेदबिन्दुसमुत्थानि न विनश्यन्ति राघवे दोषमत्यानि तत्रैव दृश्यते परिचारिणे श्रवणि सबरी नाम काकुत्स्थः चिरजीविनी स्वां तुतर्मिः स्थितः नित्यं सर्वभूतनमस्कृतं पुष्पः देवभूमं रामः स्वर्गलोकं गमिष्यति ततस्तत्राम अम्बायास्तेरमाश्रित्य पश्चिमम् आश्रमस्थानम् अदुलं गृह्णं काकुत्स्थ पश्यसि न तत्र आक्रमितुं नागः शक्नुवन्ति तमाश्रमम् विविधस्तत्र वै नागः वनेः तस्मिंश्च पर्वते विशेषतः मदङ्गस्य विधानाप्तश्च कारणं मदङ्गवनमित्येव विश्रुतं रघुनन्दन तस्मिन्नन्तरसङ्घासे देवारण्योपमे वने नानाविहङ्गसङ्कीर्णे रंस्यसे रामनिर्वृतः ऋष्यमुखस्य पम्बायाः पुरस्तात् पुष्पितत्रमः सुदुःखारोहणो नाम शिशुमाः अपि रक्षितः उदारब्रह्मणः चैव पूर्वकाले विनिर्मितः शयानपुरुषो राम तस्य शैलस्य मूर्तनि यस्तप्ने लभते तत् प्रवृत्तः अधिगच्छति नत्वेन विषमाचारः पापकर्मादिको रोहति यस्तु तन्म विषमाचारः पापकर्मादिरोहति तत्रैव प्रहरन्त्येनं सप्तमादाय राक्षसः तत्राभिः शिशुनाहान् आहाक्रान्त श्रूयते महान् पीडितां राम पम्बायां मदङ्गारण्यवासिनां शक्तः रुद्रधाराभिः संहत्य परमत्पिबाः प्रचरन्ति पृथक्कीर्णां मेघवर्णस्तरस्विनः देतत्रपित्तः पाणिजं विमलं शीतमव्ययं निर्वृतः सविकाहन्ते वनानि वनगोचराः वृक्षंश्च तीबीनश्चैव नीलकोमलप्रभान् कुरून् अभेदपजयान् पृष्ठः सोऽहं तहास्यसि रामकस्यत्तु शैलस्यः महति स्वोपदे गुहा शिलाविदाना काकुत्स्थदुःखं शास्यः प्रवेशनं तस्य गुहायाः प्राक्द्वारे महान् शीतोदुःखो हृदः फलमूलान्वितः रम्यः नानामृगसमावृतः तस्यां वसतिः सुग्रीवश्चतुर्भिः सकबाणैः कदाचित् चकरः तस्यः पर्वतस्य अवतिष्ठते कबन्धस्थ अनुशास्त्यैवं तावुभः रामलक्ष्मणौ शक्तिः भास्करवर्णाभः ये जरोचितवीर्यवान् सन्तुकस्तं महाभागं कबन्तं रामलक्ष्मणौ कस्थितत्वं रजस्वेदि वाक्यमूचदुरन्तिके संयुतं कार्यसिद्ध्यर्थं विधिः दावब्रवीत् स च सुप्रीतौ दावाणिज्ञाप्यः कबन्तः प्रस्थितस्तदा स तत् कबन्तः प्रतिपत्त्यरूपं मृतप्रियाः भास्करतुल्यदेहः यदर्शयन् राममवेक्ष्य सुतस्तः सख्यं गुरुष्वेदि पदाप्त्युवाच इत्यस्य श्रीमद्रामायणे वाल्मीकि आदिकाव्ये षड्विंशतिसहस्रायां संहितायाम् अरण्यकाण्डे ऋष्यमुखमार्गदहनं नाम 370तमः सर्गः। श्री हरे नमः श्री हरे नमः श्री हरे नमः जानिकान्तस्मरणं जय जय राम राम। 74వ सर्गं चतुस्सप्ततितमः सर्गः सबरीस्वर्गप्राप्तिः। सबरीस्वर्ग वैकुण्ठத்தை அடையது सबरीக்கு वैकुण्ठ प्राप्ति படிக்கணும்। चतुस्सप्ततितमः सर्गः सबरी स्वर्गप्राप्तिः। दौ कपन्तेन तं मार्गं पम्बायाः दर्शितं वने तस्तत् दिशं गृह्य प्रदेशमे दुबरात्मजौ तौ शैलेष्व आचितान् नैहान् श्रौत्रकल्पफलान् उत्क्रमान् प्रेक्षन्तः जग्पद दृष्टं सुग्रीवं रामलक्ष्मणौ
तत्र शैलपृष्ठे तु तौ वासं रामलक्ष्मणौ पम्बाया पश्चिमं धीरमं राघव उपतस्ततुः तौ पुष्करिण्यः पम्बाया स्थिरमासाद्य पश्चिमम् अवस्थितं ततस्ततः सपर्यां रम्यमाश्रमं तौ तमाश्रमम् आसत्यः त्रिमैर्बहिर्विरावृतं सुरम्यम् अभिवीक्षन्तौ शबरीम् अप्युपेयदुः द्वौ च दृष्ट्वा ततः सिद्धः समुत्थाय कृताञ्जलिः रामस्य पादचक्रः लक्ष्मणस्य च धीमतः पात्यमाचमनीयं च सर्वं प्रादात्य यदाविधिः रामोवाच ततो रामः श्रमणीं संस्थितव्रताम् कश्चित्ते निर्जितः विघ्नः कश्चित्ते वर्तते तपः कश्चित्ते नेदक्रोधः आहारस्य तपोदने कश्चित्ते नियमः प्राप्तः कश्चित्ते मनसः सुगम् कश्चित्ते गुरुशुश्रूषः सबलः चारुभाषिणी रामेण तापसि पृष्टः सा सिद्धः सिद्धसम्मदा शशंस सबरी वृत्ता रामाय प्रत्युपस्थिता अत्यकृत्वा तपस्सिद्धिस्तव सन्दर्शनात्मया अत्यमे सबलं तप्तम गुरवश्च सुपूजिताः अत्यमे सबलं जन्मः स्वर्गस्यैव भविष्यति त्वयि देवपरे रामपूजिते पुरुषशव चक्षुषा तव सौम्येन पूतस्मि रपणन्तन गमिष्याम्य यक्षयां लोकांश तत्त्वप्रसादात् अरिन्दम शत्रुकुटं त्वयि प्राप्तेः विमानैरतुलप्रभैः गिरस्ते दिवमारूढा यानहं पद्यचारिषं वैश्चाहम् उक्तः धर्मक्षः महाबाहिर्महर्षिभिः आगमिष्यति ते रामः सुपुण्यम् इममाश्रमं तदेह प्रतिगृहीरभ्यः स्वामित्रे सखितो अदितिः तं च दृष्ट्वा वरां लोकान् अक्षयांस्त्वं गमिष्यसि मया तु विविधमतन्यः सञ्चितं पुरुषशव अदत्य पुरुषचक्रः पम्बायास्तीरसम्भवम् एवमुक्तस्य तर्वत्वः सबर्यां सर्वरीमिदं राघवप्राह विज्ञानः तां नित्यम् अबहिष्कृतां धनसकाशस्तत्त्वेन प्रभावं ते महात्मनः सुधमं प्रत्यक्षमिच्छामि सन्त्रष्टुं यदि मन्यसे एतत् वचनं श्रुत्वा रामं वक्त्रात् विनिश्रुतं सबरि दर्शयामास तावुपो तत्परं महत् पश्यमेघ गणप्रख्यं मेघपक्षिसमाकुलं मदङ्गमनम् इत्येवः विश्रुतं रघुनन्दन विहतिः भावितात्मानः कुरवं मे महावने जिह्वांश्चक्रिरे देहं मन्त्रभूजितम् एवं प्रत्यक्तस्थले देवीन् यत्र देमे सुसत्कृताः पुष्पोपहारं कुर्वन्तिः श्रमादुत्तेभिः करैः तेषां तव प्रभावेन पक्षात्यापि रघुत्वः चोदयन्ति दिशः सर्वः श्रियः वेद्यो अदलप्रवाः असक्तवद्भिस्तैर्गन्तुम् उपवासश्रमालसैः चिन्तितः अप्यागतान् पश्य संविदान् सप्तसागरान् यदा विशेषैस्तैर्न्यस्ता कल्कलः पादपेष्पिः अत्याविनावशुष्यन्ति प्रदेशे रघुनन्दन देवकार्याणि कुर्वद्भिर्यानिमानि कृतानि वै पुष्पैः कुवलैः सात्तं म्लानत्वं नोपयान्ति वै तस्तमणमिदं सृष्टं श्रोतव्यं च श्रुतं त्वया तदिच्छाम्य अनुज्ञातः त्यक्तमेतत् कलेवरं तेषाम् इच्छाम्यहं गन्तुं समीपं भावितात्मनां मुनीनाम् आश्रमः येषामहं च परिचारिणी धर्मिष्ठं तु वशश्रुत्वः राघवः सकलक्ष्मणः सहस्रमतुलं देवे आश्चर्यमिति चाब्रवीत् रामोवाच ततो रामः शबरीं संस्थितव्रताम् अच्युताहं त्वया भक्त्यः कच्चकामं यदा सुखं व्यक्तत्वजल्लावृत्तः क्षीरकृष्णाचिलाम्बरः तस्मिन् मुहूर्ते शबरिः देहं जीर्णं जिघासति अणुत्यादप्तरामिणः उत्पात्मानं उदाशने ज्वलत्पावकसङ्गासा स्वर्गमेव जघामसा दिव्याभरणसंयुक्तः दिव्यमाल्यानुलेपन दिव्याम्बरधरः तत्र बभूव प्रियदर्शन विराजयन्ति तं देशं विद्युत्सौदामणि यदा यत्र ते सुकृतात्मानो विहरन्ति मम महर्षयः तत्पुण्यं शबरी स्थानं जघामात्मसमाधिना इत्यस्य श्रीमद् रामायण वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रकालीन संहितायाम् आरण्यकाण्डे शबरी स्वर्गप्राप्तिर्नाम 7सप्ततितमः सर्गः।
श्री हरे नम शरणम शरणम है जानिकांत स्मरण जय जय राम राम 75 सर्गम पंचसप्ततितम सर्गः पंबा दर्शनम दिवं च तस्यां यादायां सवर्ग्यां स्वेन तेजसा लक्ष्मणेन सह भ्रात्रा चिन्तयामास राघवः स चिन्तयित्वा धर्मात्मा प्रभावं तं महात्मनाम् इदकारणं एकाक्षरं लक्ष्मणं राघव अब्रवीत् दृष्ट अयम् आश्रमः संयः अपाश्चर्यः कृतात्मनां यस्वस्तमृगशार्दूलो नानाविहगसेवितः सप्तानं च समुद्राणां येषु तीर्थेषु लक्ष्मणः तपस्सृष्टश्च विधिवत् पितरश्चापि तद्विदाः प्राणष्टमशुभं तत्तत् कल्याणं समुपस्थितं तेन सत्त्वेन सृष्टिं मे मनोः लक्ष्मण सम्प्रति यदि हि नरव्यक्रः शुभं वाविर्भविष्यति तदा कच्छः गमिष्यावः कम्बां तां प्रियदर्शनां दृश्यमोह गिरिर्यत्रः नादिद्वर्हे प्रकाशते यस्मिन् वसति धर्मात्मः सुग्रीवो अंशमद सुतः नित्यं बाले भयत्रास्त चतुर्भिः सकलबाणभिः अवित्परे चरितं दृष्टं सुग्रीवं बाणऋषभं तदिदं हिमे संयः सीतायाः परिमार्गणम् एवं प्रमाणं तं विधीरमं रामः सौमित्र्यब्रवीत् गच्छावस्त्वरिदं तत्र होमाभिः परते मनः आश्रमाप्तः ततस्तस्मान् निष्क्रम्य स विशाम्पतिः आजगामः ततः पद्मात्म लक्ष्मणेन सह प्रभुः स ततः पुण्यम् उदारजनसेवितां नानात्रिमलदाकीर्तम पम्बां पाणीयवाहिनीं तत्र हि सौकन्तिकैस्तान्द्रां शुक्लां कुमुदमण्डलैः नीलां कुवलयो गाढिर्बहुवर्णं खदुदामिव सदाम् आसत्य वै रामः दूराद् उदगवाहिनीं मदङ्गसरसन् नाम हृदम समवगाहत अरविन्दोत्त पलवतीम् अरविन्दोत् उद्बलवतीं पद्मसौगन्धिकायुधां पुष्पिताम्र मनोभेदं बर्हिणोत्कृष्टनादितां कलगर्बीजपूरश्च दवैः शुक्लत्रिमैस्तदा पुष्पितः करवीरश्च पुन्नाकश्च सुपुष्पितः मालतिकुन्दगुल्मैश्च पण्डिरे निचुलैस्तदा अशोके सप्तपर्णश्च केदगैः अधिमुक्तगैः अन्यश्च विविधैः वृक्षैः प्रमदामिव भूषितां समीक्षमाणो पुष्पार्त्यः सद्वदः विपुलद्रुमं गोयष्टिगैश्च अर्जुनैगैः सदवत्सस्य कीरकैः वेदश्चान्यश्च विहगैर्नात्रितं तु वनं महत् अधः जगपुत्राव्यक्तः राघवो सुसमाहितौ तत्परं चैव सरसः पश्यन्तौ सगुणैर्युधं स तदर्श तदप्रापम्बां सितबालिनिधि शुभां दक्षनानाश्रवणां पादभिरुपशोभितां स रामः विविधान् वृक्षान् सरांसि विविधानि च पश्यन् कामापि सन्तप्तः जगाम परमं हृदं पुष्पितोपवणोभेदां सालचम्बकशोभितां सत्पदौग समाविष्टां श्रीमतीं अतुलप्रभां स्फटिकोपं मधोयाट्यां सक्षमालुक संयुतां सदां दृष्टः पुनः पम्बां भक्तसौगन्धिकयुतां इत्युवाचः तदा वाक्यं लक्ष्मणं सत्यविक्रमः अस्य स्थिरहेतुपूर्वक्तः पर्वतः तादमण्डितः ऋष्यमुख इति ख्यातः पुण्यः पुष्पितपादवः हरेरक्षरजोनाग्नः पुत्रस्तस्य महात्मनः अत्यस्तित्तममहाविद्यः सुग्रीव इति विश्रुतः सुग्रीवम् अविगच्छत्वं वाणरन्त्रनरषभ इत्युवाच पुनर्वाक्यं लक्ष्मणं सत्यविक्रमं राजपृष्ठेन देनः वस्यामासक्तं चेतसा अदं मया विना शक्यं सीतां लक्ष्मणजीवितम् इत्येवमुक्त्वा मदनाभिपीडितः स लक्ष्मणं वाक्यम् अनन्य चेतसं विवेशपम्बां नलिनीं मनोहरां रघुत्तमः शोकविषात् अयन्त्रितः तदो महत्पद्म सुदूरसङ्क्रमः क्रमेण कर्तः प्रतिकूलतन्वनम् अदर्शपम्बां सुपदर्शकानुनाम् अनेकनानाविधपक्षिजालकाम् एतेष श्रीमद् रामायणे वाल्मीकिआदिकाव्ये सहस्रीयां संहितायाम् अरण्यकाण्डे पम्पादर्शनं नाम 75तमः सर्गः।
श्रीमद् वाल्मीकि रामायणे अरण्यकाण्डे सम्पूर्णः। श्री हरे नमः श्री हरे नमः श्री हरे नमः। जानिकान्तस्मरणं जय जय राम राम। सीतापते राम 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 राम। श्री राम नाम संकीर्तन की जय। श्रीमद् वाल्मीकि रामायणम अद किष्किन्धाकाण्डः। किष्किन्धाकाण्डम् आरम्भं முதல் அத்தியாயம் முதல் சர்க்கம் பிரதம சர்க்கः रामविप्रलम्बावेशः सदा पुष्करिणीं गत्वः भक्तोत्पलजशाकुलां रामसौमित्रिसहितः विललाभाकुलेन्द्रियः तस्य दृष्ट्वेदाम हर्तः अष्टादीन्द्रियाणि सकन्दर्हे स कामवशमापन्नः सौमित्रिमिदमब्रवीत् सौमित्रे सौभृते बम्बः वैदुर्य विमलोतः पुल्लपत्पत्फलपदी शोभितः विविधैर्मैः सौमित्रे पश्य बम्बायाः कारणं सुप्रदर्शनं यत्र राजन्ति शैलाभा सुमा शशिकरा इव मां तु सौभापि सन्ततम् आदय पीडयन्ति वै भरतस्य च दुःखेन वैदह्य हरणेन च शोकात्तस्यावित्तिमे पम्बः स्वपदेः चित्रकारण विवगीर्णः बहुविधैः पुष्पैः सीतोदका शिवा अनिलेरपि सञ्जन्नः इत्यर्थं सुप्रदर्शन सर्वव्याळ अनुचरिता बृहत्पिच समाकुला अधिकं प्रीतवाद्ये तन्न नीलपीतमत्तु सात्फलं प्रमाणमविधैः पुष्पैः परिस्तवमे दिवात्पिदं पुष्पभारसमृत्तानि शिखराणि समन्ततः लताभिः पुष्पिताक्राभिरुपगूढानि सर्वतः सुगानिलो अयं सौमित्रिः कालः प्रचुरं मन्मदः कान्तवान् सुरभिमासो जातपुष्पफलत्रमः अस्य रूपाणि सौमित्रिः वनानां पुष्पशालिनां सृजतं पुष्पवर्षाणि द्वयमुचामिव तस्तिरेषु च रम्येषु विविधः गाननत्रमः वायवेगप्रचलितः पुष्पैरविकिरन्ति द्वां परिधिः पदपाणिश्च पादपस्तैश्च मार्दः कुसुमैः पश्य सौमित्रिः क्रीडन्निव समन्ततः यक्षिपण्डविविधः शाखाः नागाः नम कुसुमोत्कचाः मार्दश्चलितस्थानैः षट्पदैरनुकीयते मत्तकोकिल सन्नादे नर्तयन्निव पादपान् शैलगन्धर्वनिष्क्रान्तः प्रगीतः इव चाणिलः तेन वीक्षपिता पदात्यर्थं पवनेन समन्ततः अमिः संसक्तशाखाक्षरः तदितः इव पादपाः स एष सुसुखसंस्पर्शः वादिः चन्दनशीतलः गन्धमप्यावहन् पुण्यं क्षमापणयनो अनिलः अनिपवनविक्षिप्तः प्रणदन्तीव पादपः षट्पदैरनुकूजद्भिः वनेषु मद्गन्तिषु गिरिप्रस्थेषु रम्येषु पुष्पवद्भिर्मनोरमैः संसक्तशिखरः शैलः विराजन्ते महात्रुमैः पुष्पसञ्जनशिखरः मार्दक्षोभचञ्चलाः अमीः मधुकरोत्तंसा सहितैव पद्पादपः सुपुष्पितं स्तुः पश्येमान् कर्णिकारान् समन्ततः हाडगप अधिसञ्जन्नान् नरान् पीताम्बरानिव अयं वसन्तः सौमित्रिः नानाविहगनादितः सीताया विप्रहीनस्य शोकसन्दीपनो मम मां हे शोकसमाक्रान्तं सन्ताप यदि मन्मथः हृष्टः प्रपदमाणश्च माम् आह्वयति कोकिलः एष तात्योः गो हृष्टो रम्ये वननिर्जरे प्रणदन् मन्मथाविष्टं शोचयिष्यति लक्ष्मण सत्त्वैतस्य पुरः शब्दमाशमस्थिता आशमस्ता मम प्रियः ममाहूय समुदितः परमं प्रत्यनन्तद एवं विचित्रः पदकः नानारावविराविनः
वृक्ष कुल्मलदा पश्य संवदन्ति समन्ततः विमिषः वेगः पुंभिर् आत्मव्यूहा अभिनन्दिताः रङ्गराज प्रमुदितः सौमित्रिः ब्रदरस्पराः आस्य कुलेः प्रमुदितः सगुणः सङ्गसस्तिः तात्युः रदि विक्रन्तैः पुष्पोगिल हृदैरभि स्वनन्ति बालवास्तेमे ममानङ्गप्रदीपणः अशोकस्य तपकाङ्कार षट्पतस्पण विस्पणः माहिं बल्लवदाम्राचिर् असन्ताग्निः प्रत्यक्ष्यति नहितां सूक्ष्मपक्ष्माक्षिं सुकेशिमे मृदुपाशिनीम् अवश्यतां सौमित्रिः जीविते अस्ति प्रयोजनम् अयं हि तैरस्तस्यः कालः रुचिरगानः कोकिलाकुल सीमन्तो दैरायः ममानग मन्मदायासं सम्भूतः वसन्तगुणवर्तिनः अयं वां दक्षिणक्षिक्रम शोकाक्षी नचराधिप आवश्यतस्तम तैतम पश्यतः रुचित्रमान् ममायम् आत्मभवोः भूयस्तम उभयास्यति अदृश्यमानः पैतैः शोकमवर्तयतीह मे दृश्यमानः वसन्तश्च स्वेदसंसर्ग दूषकः मां हि सः मृगसापक्षी चिन्ताशोकबलात्कृतं सन्तापयति सौमित्रे क्रोधश्चैत्रो वनानिल अमे मयूरः सोमन्तः प्रनृत्यन्तं ततस्ततः स्वै पक्षिः पवनत्वदैरवाक्षिः स्फाटिकैरिव शिखिनिभिः परिवृतास्तः एतैः मदमूर्छिताः मन्मदापि परितस्य मम मन्मदवर्तनः पश्यः लक्ष्मणः नृत्यन्तं मयूरम् उपनृत्यति शिखनिः मन्मदातेषा भर्तरं गिरिशांशु रामेव मनसा रामम मयूरः अप्युपदावति विरत्य रुचिरवक्षः हृदय उपहसन्निवः मयूरस्यः अणेनूनं रक्षसा न कृता प्रिया तस्मात् नृत्यति संयेषु वनेषु सककान्तया मम त्वयं विना वासः पुष्पमासेः सुदुःखः तस्य लक्ष्मण संरागं दीर्घक्योनि गदेष्पभि यदेशः शिखिनिः कामात् भर्तारम् अभिवर्तते मम चेपं विशालक्षिः जानकिः जातसम्भ्रम अदेन अभिवर्त्येत यदि नावस्तुता भवेत् तस्य लक्ष्मणपुष्पाणि निष्फलानि भवन्ति मे पुष्पपादं समृप्तानां वनानां शिशात्यये रुचिराण्यल्पी पुष्पाणि पादपानाम् अदृश्य निष्फलानि महीं गान्ति समं मधुकरोत्करैः हदन्ति कामिदः सकुणः सङ्गशक्कलम् आह्वयन्तः यवान्यन्यहं कामोन्मादकरा मम वसन्त यदि तत्रापि यत्र मे वसति प्रिया नूनं भरवसः सीता साभिः शोचत्यहं यदा नूनं नदः वसन्तो अयं देशं सुसृति यत्र सा कथम् असितवत्पाक्षी वर्तयेत् स मया विना अथवा वर्तते तत्र वसन्तो यत्र मे प्रियया किं करिष्यति शुश्रूणि साधुः निर्वत्सिता परैः श्यामपत्रफला साक्षी मृदुपूर्वा अभिभाषिणी नूनं वसन्तम् आसाप्यः परित्यक्ष्यति जीवितं दृढहृदयः बुद्धिर्मम सम्प्रति वर्तते नाडं दत्तगीतं सीतः सात्ति मत्विरहं गदा मयि भावहि वैदेह्या तत्पदो विनिवेशितः ममापि भावः सीतायाः सर्वतः विनिवेशितः एष पुष्पवहो वायुः सुखस्पर्शः हिमावहः तं नाम विचिन्तयद् कान्तम पावकप्रतिमा मम तदा सुखमहं मन्येयं पुरा सह सीतया मार्दस्य विनाः सीतां शोकं वर्तयते मम तां विनस्य विहङ्गो असौ पक्षिः प्रणदितस्तदा वायसः पादपगदः प्रहृष्टम् अभिनन्दति एष वै तत्र वैदेह्यः विहगः प्रतिहारकः पक्षिमां तु विशालक्ष्यः समीपम् उपनेष्यति शृण्लक्ष्मणसन्नादं वणेः मद विवर्तनं पुष्पिताक्षेषु वृक्षेषु प्रजानाम उपकूजतां प्रक्षिप्ता भवने नेदम्
भवनेनैदम् असौ तरगमञ्जरीं षट्पदः सकसाप्येदि मदद्दूतामिव क्रियां स्वामिनामयम् अत्यन्तम् शोकवर्तनः स्तवकैः ब्रह्मणोत्तरक्षिप्तैः मां स्थितः अमिलक्ष्मण दृश्यन्ते सुतः कुसुमशालिनः विप्रमोत्सिक्तं मनसः साङ्गराः नरा इव स्वामित्रे पश्य अम्बायाश्चित्रासु वनराजिषु किन्नरः सरसाद्वलः विचरन्ति अधस्ततः इमानि शुभकन्तीनिः पश्य लक्ष्मण सर्वशः नलिनादिः प्रकाशन्ते जले तरुणसूर्यवत् एषा प्रसन्नसलिलः पद्मनीलोत्पलबलायुधा अंशकारुण्डवाकीर्ण अम्बासौगन्तिकान्विता जले तरुणसूर्याभिः षट्पदाहद केसरैः पङ्कजैः शोभैः पम्बः समन्तात् अभिसम्भृता चक्रवाकायुधा नित्यं चित्रप्रस्थवनान्तरा मादङ्गमृगयुधश्च शोभते सलिलातिभिः पवनाहित वेगाभिर्ऊर्मिभिः विमले अम्बसि पङ्कजानि विराजन्ते दाड्यमानानि लक्ष्मण तत्र विशालक्ष्मी सततम प्रियं पङ्कजम् अवश्यदो मे वैदेही जीवितं नाभिरोचते अहो कामस्य वामत्वं यो गदामपि दुर्लभां स्मारयिष्यति कल्याणधरवादिनीं सख्यः धारयितुं कामः भवेत् अप्यागता मया यदि भूयो वसन्तो मां न हन्यात् पुष्पितत्रिमः यानि स्मः रमणीयानि तया सह भवन्ति मे तान्येव रमणीयानि जायन्ते मे तया विना रत्नकोश पलाशालिः दृष्टिर्हि भङ्ग्यते सीतायाः नेत्रकोशाभ्यां सदृशा नीति लक्ष्मण पद्मकेसर संसृष्टः वीक्षान्तर विनिश्रुतः यस्वासः इव सीतायाः वादिः वायुर्मनोहरः स्वामित्रे पश्य बम्बायाः दक्षिणे गिरिसानुनि पुष्पितां कर्णिकारस्ति यष्टिमे परमशोभनाम् अधिगमशैलराजो अयतादिभिः सुविभूषितः विचित्रं सृजते रेणु वायुवेग विकटितं गिरिप्रस्थास्तु सौमित्रे सर्वतः सम्प्रपुष्पितैः निष्पत्रैः सर्वतः रम्यैः प्रदीप्ता इव किंसुकैः पम्बातीरहस्ते मे संसक्ता मधुकन्तिनः माणदिम अक्लिकाशन्दाः परवीराश्च पुष्पिताः केदक्य सन्तुमारश्च वासन्त्यश्च सुपुष्पिताः मातुभ्यः कान्तपूर्णाश्च कुन्दकुल्माश्च सर्पशः श्रीबिल्वः मधुकाश्च मञ्जुलः बकुलास्तदा चम्पकास्तिलकाश्चैव नागवृक्षः सुपुष्पिताः नीवाश्च अरुणाश्चैव खर्जराश्च सुपुष्पिताः वत्पकाश्चोपशोभन्ते नीलाशोकाश्च पुष्पिताः गोत्राश्च गिरिपृष्ठेषु सिंहकेसरपिञ्जराः अङ्गोलाश्च कुरण्डाश्च पूर्णः पारिपत्रकाः सूदः पाडालयश्चैव कोपिताराश्च पुष्पिताः मुचिलिन्द अर्जुनाश्चैव दृश्यन्ते गिरिसानुषु गेदगोत्तालकाश्चैव शिरीषः शिंसवादवाः साल्मल्यः किंसकाश्चैव रक्तः पुरपकास्तदा तिनिशः नक्तमालाश्च सन्दलः स्पन्दलास्तदा चिन्तालाश्च तिलकश्चैव नागवृक्षाश्च पुष्पिताः पुष्पिताक्राभिरदाभिः परिवेष्टितान् प्रमाण्य पश्यः सौमित्रेः पम्बाया रुचिरान् बहून् पादविक्षिप्तविडभान् यदा सन्नान् प्रमाणिभान् तदाः समनुवेष्टन्ते मत्ता इव वरस्त्रियः पादपादपं गच्छैलाच्छैलं मणात्मनं पादिः नैगरसास्पाद सम्मोदित इवानिलः केचित् पर्याप्तकुसुमाः पादपः मधुकन्तिनः केचित् मुकुलसंवेदाः श्यामवर्णा इवा बभुः इदं मृष्टमिदं स्वादुः प्रफुल्लमिदं वेद्यवि रागमत्तमधुगः
कुसुमेषु आवलीयते विलयः पुनरुत्पत्तिः सकसान्यत्र गच्छति मधुलक्तः मधुकरः पम्बातीरत्रमेष्पसौ इयं कुसुमसङ्गातिर्भुवास्तीर्णः सुखाकृता स्वयं निवेदितैर्भूमिः शयनं कस्तरैरिव विविधैः पुष्पस्तैर्येव नागसानुषु विशन्नैः पीतरक्ता हि सौमित्रिः कस्तरा कृताः हेमन्ते पश्यः सौमित्रिः वृक्षाणां पुष्पसम्भवं पुष्पमासे हि तरवः सङ्घर्षादिव पुष्पिताः आह्वयन्त इवान्योन्यः नागः षट्पदानादिताः कुसुमोत्तं संविडवा सोमन्ते बहुलक्ष्मण एष कारण्डवः पक्षिः विकाख्य सलिलं शुभं रामदेहे कान्तया साप्तम कामम् उद्दीपयन् रमम मन्दाकिन्यास्तमेदम रूपमेवं मनोहरम स्थानः जगति विख्यातः गुणास्तस्य मनोरमः यदि दृश्येदः सात्विः यदि शेख वसेमहि स्मृतियं न शक्राः न अयोध्यायै रघुत्तम न ह्येवं रमणीयेषु सात्फलेषु तया सह रमदो मे भवेत् चिन्ता न स्पृहान्येषु वा भवेत् आमिः विविधैः पुष्पैस्तरुः रुचिरच्छदाः पारणे अस्मिन् विनः कान्तं चित्तमुन्मादयन्ति मे वर्षशीतजलां क्षेमं सौमित्रिः पुष्करायुधां चक्रवाहा अनुचरितां कारण्डवनिषेवितां तवैकंश्च सम्पूर्णां वराहमृगसेविताम् अधिकं शोभते पम्बा विगुजद्विर्विहङ्गमैः देवयन्तीव मे कामं विविधः मुदितात्मजः श्यामं चन्द्रमुखीं श्रुत्वा प्रियां पद्मनिपेक्षणां तस्य सानुषु चित्रेषु मृगिभिः संवितान् मृगान् वां पुनर्मृगसापाक्ष्या वैदेह्या विरहीकृतां यदयन्तीव मे चित्तं संचरन्तस्ततस्ततः अस्मिन् सारणे रम्यं हि मत्तत्यजकणायुधे पश्येयं यदिदामुतान्ताम् अधस्वस्ति भवेन्मम जीवेयं खलु सौमित्रे मया सह सुमत्यमा सेवदे यदि वैदेही पम्बाया पवनं सुगम तत्त्वसौगन्तिकमहं शिवं शोकविनाशनं कन्यालक्ष्मणसेवन्ते अम्बो उपवनमारुदं श्यामः पद्मफलासाक्षी प्रिया विरहिता मया पदं धारयति प्राणान् विवशः जनकात्मजा किं न वक्ष्यामि राजानं धर्मक्त्यं सत्यवादिनं सीताया जनकं पृष्टः कुशलं जनसंसदि या माम् अनुगतः ग्रन्थं पितः प्रस्तावितं वनं सीता सत्पदमास्ताय वक्वन् सा वर्तते प्रिया तया विहीनकृपणः कथं लक्ष्मण धारये या माम् अपगतः राजपृष्ठं विगतचेतसं तच्चार्वञ्चित पक्षमाक्षं सुगन्ति शुभम् अव्रणम् आभस्यतो मुखं तस्यः सीततीव मनोममः स्मृतहास्यान्तरयुतं गुणवन्मधुरं हितं वैदह्यवाक्यमधुरं कथः श्रोष्यामि लक्ष्मण सात्यदुःखं वने श्यामः सा मां मन्मथकर्षितं अष्टदुःखेन हृष्टेभः सात्विः सात्वाप्यभाषत किं न वक्ष्यामि हि कौसल्यायाम् अयोध्यायां मृदुवात्मज वसा स्तुषेति पञ्चन्तीं पदं चादि मनस्विनी तच्च लक्ष्मण पश्यत्वं वरदमं प्रातृवत्सलं न ह्यहं जीवितं सक्तस्तामृते जनकात्मजाम् इति रामं महात्मानं विलपन्तम् अनाथवत् उवाच लक्ष्मणो राधः वचनं युक्तमव्ययं संस्पन्द रामवर्तन्ते मास च पुरुषोत्तम नेतृषाणां मदिर्मन्ता भवत्यकलशान्पणां कृत्वः वियोगजमदुक्तम त्यजः स्नेहं प्रियजने अधिस्नेहः परिष्पाङ्गात् अर्तिरात्रापि दह्यते यदि गच्छति पातालं ततोह्यधिकमेव वा सर्वतः रावणस्तावन्न भविष्यति राघवः प्रवृत्य लप्यतां तावत् तस्य पापस्य रक्षसः अधो हास्यति वा सीतां निधनं वा गमिष्यति यदि याति हि दिदर्गर्भं रावणसहसीतया तत्राप्यनं हनिष्यामि न चेत् दास्यति मैथिलीं स्वास्थ्यं वत्रं वजस्वाद्यः त्यज्यतां कृपणामदीः अत्र हि नष्टकार्यार्थैर्नायत्नेनादिगम्यते
उत्साह बलवानार्य नास्त्युत्साहात् नास्त्युत्साहात् परं बलं स्वोत्साहस्यास्ति लोकेषु न किञ्चिदपि दुर्लभम् उत्साहवन्तः पुरुषा नावसीदन्ति कर्मसु उत्साहमात्रमाश्रित्य प्रतिलप्स्याम जानकीं त्यज्यतां कामवृत्तत्वं शोकं संशयस्य पृष्ठतः महात्मानं हृतात्मानम् आत्मानं नावबुध्यसे एवं सम्बोधितस्तत्र शोकोपहतचेतनः नष्टशोकं च मोहं च ततः दैर्यमुपागमत् स्व अप्यतिक्रमात् अव्यक्रस्ताम् अचिन्त्यपराक्रमः रामपम्बां सुरुचिरां रम्यां पारिप्लवत्प्रभां निरीक्षमाण सकसः महात्मा सर्वं वनं निर्जरगन्धरांश्च उत्प्यक्तचेता सकलक्ष्मणेन विचार्य भूकोपहतप्रतस्ते तन्मत्तमादङ्गविलासगामी गच्छन्तमव्यक्रमणा महात्मा स लक्ष्मणो राघव इष्टचेष्टो रक्ष धर्मेण बलेन चैव दावृश्यमुगस्य समीपचारिः चरन् ततस्सात् अद्भुतदर्शनीयो सागा मृगाणाम् अधिपस्तरस्भिः विदत्रसे नैव विचेष्ट किञ्चित् सदो महात्मः कदमन्तगामिः सागा मृगस्तत्र चिरं चरन्तौ दृष्ट्वा विषादं परमं जगामः चिन्तापरीतो भयभारमग्नः तमाश्वं पुण्यसुखं शरण्यं सदैव साहं मृगसेवितान्तं तस्ताश्च तस्तः हरयोः अभिजग्मुर्महोजसौ राघवलक्ष्मणौ तौ इत्याशः श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रकां संहितायां किष्किन्धाकाण्डे राम विप्रलम्बा आवेशो नाम प्रथमसर्गः। श्री हरे नमः श्री हरे नमः श्री हरे नमः जानिकान्तस्मरणं जय जय राम राम। ரெண்டாவது சர்க்கம் அது द्वितीय सर्गः सुग्रीवमन्त्रः तौ दृष्टः महात्मानं प्रादुरो रामलक्ष्मणौ वरायुधतरौ वीरसुग्रीवः सङ्केतो अभवत् तत्विघ्नहृदयः सर्वादशः समवलोकयन् न व्यतिष्ठतः कस्मिंश्चिद्देशे वानरपुङ्गवः नैव चक्रे मनस्थाने वीक्षमाणः महाबलौ कवेः परमवीरस्य चित्तं व्यवससादः चिन्तयतस्य तन्मत्तः विमृश्य गुरुलाघवं सुग्रीव परमोद्विग्नः सर्वैरनुचरैः सह सचिवेत्यस्तु सुग्रीवप्लवकादिपः शशंस परमोद्विग्नः पश्यंस्तः रामलक्ष्मणौ वेदो वनमिदं दुर्गम पाळिप्रणिहितो ध्रुवं सत्पुनः चीरवसनो प्रचुरन्ताभिघागौ ततः सचिवा दृष्टः परमतन्विनौ जग्मुं गिरिददात्तस्मात् अन्यच्चिकरमुत्तमं जयकृष्णम् अधिगम्याद योधवर्षभं हरिहो बाणश्रेष्ठं परिवार्योपतस्थिरे एकं येघाय नगदा रममाणः गिरेर्गिरिं अकम्पयन्त वेगनः गिरिनाम शिखरान्यपि तदशाखां मृगः सर्वैः प्लवमाणः महाबलः पवञ्चश्च नगांस्तत्रः पुष्पितान् दुर्गसंश्रितान् आप्लवन्तो हरिवरः सर्वदस्तं महागिरिं मृगमाजारसाधोस्तात्रासयन्तो ययुस्तदा तद सुग्रीव सचिवा पर्वतेन्द्रं समाश्रिताः सङ्गम्यः कविमुख्यानः सर्वैः प्राञ्जलयः स्थिताः तदस्तं वयसंविग्नः वालिकल्पश संगीतम् उवाच हनुमान वाक्यम सुग्रीवं वाक्यगोविदः संप्रभस्त्यज्यतां येषः सर्वै वालिकृते बलान् वालिकृते महान् मणयो अयं गिरिवरः वयं स्नेहस्ति बालिनः यस्मात् उत्त्यक्तचेतस्त्वं प्रतुदः हरिपुङ्गव तं क्रूरदर्शनं क्रूरं स्नेह पश्यामि बालिनं यस्मात् तव वयं सौम्यः पूर्वजात् पावकर्मणः सनेह वालिः दुष्टत्वं नदे पश्याम्यहं वयम् अहो शाहं मृगत्वं ते व्यक्तमेव प्लवङ्गम लघुचित्तदयात्मानं न स्थापयसि यो मदो
प्रत्यविज्ञानसम्पन्नः इंगितः सर्वमाचर न ह्यगुत्यम गदो राजः सर्वबोधानि शास्तिः सुग्रीवस्य शुभं वाक्यं दशरथः सर्वं धनुमतः अदशुभतरं वाक्यं हनुमन्तम् उवाचः दीर्घबाहो विशालक्षः शरचावा आसितारिणौ पश्यन् स्यात् भयं दस्तः स्यदौ सुरसुदौभमौ प्रणिहिता वेदो संज्ञे अहम पुरुषोत्तमो राजानो बहुमित्राश्च विश्वासो नात्र हि क्षमः आरस्य मनुष्येनः विज्ञेयश्चन्नचारिणः विश्वस्तानाम् अविश्वस्ता तन्त्रेषु प्रहरन्ति प्रत्यक्षपाणि मेधाभिः राजानः भगदर्शनः भवन्ति परहन्तारस्ते न्यायः प्राकृते नरैः तौ त्वयः प्राकृते नेभः कत्वा न्यायोः प्लवङ्गमः इंगितानां प्रकारस्थः रूपव्याभाषणेन च रक्षयस्व द्वयोर्भावं प्रहृष्टमनसो यदि विश्वासज्ञान प्रशंसाभिर्इङ्गितश्च पुनः पुनः ममैव अभिमुखं स्थित्वा पृच्छत्वं हरिपुङ्गवः प्रयोजनं प्रवेशस्य पणस्यास्य दरुद्धरौ सुतात्मनो यदि त्वेदौ जानीहि त्वं प्रभङ्गम व्याभाषितैर्वा विज्ञया स्यात् दुष्टता तयोः इत्येव कविराजेन सन्दिष्टो मारुतात्मजः सकारगमने गत्यं यत्र तौ रामलक्ष्मणौ तदेतु सम्भूत्य वजस्तु तस्य तत् कपेः सुभीतस्य दुरासतस्य च महानुभावो हनुमान् यजौ तथा स तत् यत्र रामो अधिपलश्च लक्ष्मणः इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रकां संहितायां विष्णुकाण्डे सुग्रीव मंत्रो नाम तृतीय सर्गः श्री हरे नमः जानकीकान्तस्मरणं जय जय राम राम मूणा सर्गं कृष्णकाण्डं मूणा सर्गं तृतीय सर्गः हनुमत् प्रेषणम् अथो विज्ञाय हनुमान श्रीमद् वाल्मीकि रामायणे कृष्णकाण्डे तृतीय सर्गः हनुमत् प्रेषणம் हनुमानुடைய வருகை हनुमानुடைய சந்திப்பு ரொம்ப விசேஷம் हनुमत् प्रेषणम् अथ विज्ञाय हनुमान सुग्रीवस्य महात्मनः पर्वतात् ऋष्यमुखात् पुप्लवे यत्र राघवौ कविरूपं परित्यज्य हनुमान् मारुतात्मजः भिक्षुरूपं ततो भेजे षड्बुद्धितया कविः तदस हनुमान् वाचः सक्षया सुमनोक्तया विनीतवत्तु उपागम्य राघव प्रणिपत्य च आवभाषे अदतौ वीरौ यदावत् प्रशंस च सम्भुज्य विधिवत्वेरः हनुमान् मारुतात्मजः उवाच कामद वाक्यमृदः सत्यपराक्रमौ राजर्षि देवप्रतिमौ रावसौ संस्थितौ प्रदौ देशं कथमिमं प्राप्तः भवन्तौ करवर्णिनौ शासयन्तः मृगगणान् अन्यांश्च वनचारिणः अम्बादीररुहान् वृक्षान् वीक्षमाणः समन्ततः इमां नदीं सुभजलां स्वपयन्तौ तदस्विनौ धैर्यवन्तः सुवर्णाभौ गौ युवां क्षीरवासौ यशवन्तौ परभुजः पीडयन्ता विमा प्रजाः सिंहविप्रेक्षितः तीरः सिंहादिबलविक्रमौ चक्रचापनिवेचाभिः गृहीत्वः शत्रुसूदनौ श्रीमन्तव रूपसम्पन्नव वृषभश्रेष्ठविक्रमौ अस्ति हस्तो अभुजौ श्रीमन्तौ नरषभौ प्रभया पर्वतेन्द्रो अयम युवयोर् अवपासितः राजार्हा अमरप्रत्यौ कदं देशमिहागतौ तत्त्वपत्रक्षणः वीरः जडामण्डलधारिणौ अन्योन्य शत्रुषो वीरः देवलोकादिवागतौ यथृच्छयैव सम्प्राप्तः चन्द्रसूर्यौ वसुन्धरां विशालवक्षसौ वीरः मानुषौ देवरूपिणौ सिंहस्कन्धः महोत्साहो समदाविव विगोवृषौ आयुधश्च सुवृताश्च बाहव परिकोपमाः सर्वभूषणभूषार्थः किमर्थं न विभूषितः उभो योग्यावहं मन्ये रक्षितं पृथिवीमिमां स सागरवनां तत्समविन्ध्यमेरुविभूषितां इमे च तनुषे चित्रः दक्षिणे चित्राणुलेपने सकाशेर्ः यदेन्द्रस्य वज्रेः हेम विभूषितः सम्पूर्ण निशितैर्बाणे द्रोणाश्च सुप्रदर्शनाः जीवितान्तकरैर्वोरिः स्वसद्भिरिव पन्नगैः महाप्रमाणैः विस्तीर्णः तप्तः अडगभूषितौ
कर्कावेदौ विराजेते निर्मुक्ताविव बन्नगौ एवं ममं परिभाषन्तं तस्मात् हि नाविभाषते सुग्रीव नाम धर्मस्थः कश्चित् पाणरयूतपः वीरः विनिकृतो भ्रात्रा जगत्प्रमदी दुःखितः तत्रहं प्रेषितस्तेनः सुग्रीवेण महात्मना राक्षः वानरमुख्याणां हनुमान् नाम वानरः स्वाप्यां सह धर्मस्थः सुग्रीवः सख्यमिच्छति तस्य मम सचिवं वित्तमवानरं पवनात्मजं चक्षुरूपप्रतिच्छन्नं सुग्रीव प्रियगांजः ऋष्यमुखादिह प्राप्तं कामकं कामरूपेणम् एवमुक्तस्तु हनुमांस्तौ वीरः रामलक्ष्मणः वाक्यज्ञः वाक्यकुशलः पुनर्नोवाच किञ्चन एतच्छ्रुत्वा वसस्तस्य रामः लक्ष्मणं अब्रवीत् हृष्टवदनः श्रीमान् भ्रातरं पार्श्वतः स्थितं सचिवो अयं कवीन्द्रस्य सुग्रीवस्य महात्मनः तमेव काङ्क्षमाणस्य ममान्तिकम् उपागतः आविभाषस्व सौमित्रः सुग्रीव सचिवं गविं वाक्यज्ञम् अदृर्वाक्यैः स्नेहयुक्तमरिन्तम् न अन्दृक् वेदविनीतस्य न यजुर्वेदधारिणः न अन्दृक् वेदविनीतस्य न यजुर्वेदधारिणः न सामवेदविदुषः सख्यमेवं प्रभाषितं नूनं व्याकरणं प्रश्नमनेन बहुधा बहु व्याहृदानेन न किञ्चित् अपशङ्कितं न किञ्चित् अपशब्दितं बहुव्याहृदानेन न किञ्चित् अपशब्दितं न मुखे नेत्रयोर्वापि कलाडे च प्रुवस्तदा अन्येष्वपि च गात्रेषु दोषः संविदितः क्वचित् अविस्तरम् असन्दिग्धम् अविलम्बितम् अत्रुतं पुरस्तकण्टकं वाक्यं वर्तते मध्यमे स्वरे संसारक्रम संवर्णामत्तदाम् अविलम्बिताम् उच्चारयिरिः कल्याणिः वाचः हृदय पारिणीम् अणयः चतुर्यः वाचः स्त्रीस्थाणव्यञ्जनस्तया अस्य नारात्यते चित्तम् उत्तदासेरेरपि चित्तम् उत्युदासेरेरपि एवं विधौ यस्य दोषो न भवेत् पार्थिवस्य तु सिद्ध्यन्ति हि कथं तस्य कार्याणां गतयो अनग एवं गुणगणयुक्ता यस्य स्युः कार्यसाधकः तस्य सिद्ध्यन्ति सर्वर्थः सूतवाक्यप्रचोदिताः एवमुक्तस्य सौमित्रिः सुग्रीव सचिवं कविम् अप्तिभाषितवाक्यज्ञः वाक्यज्ञं पवनात्मजं नौ गुणा व्युत्पन्न सुग्रीवस्य महात्मनः तमेव वाचां मार्गाव सुग्रीवं प्लवकेश्वरं यदा प्रविश्य हनुमन् सुग्रीववचनाधिक तत्तदा हि करिष्यावो वचनात्तव सप्तमः तस्य वाक्यं निगुणं निसंयः प्रकृष्टदोभः पवनात्मज कविः मनसमादाय जयोपवत्तौ शक्यं तथा कर्तुमियेष प्राप्याम् इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सहस्रिकायां संहितायां किष्किन्धाकाण्डे हनुमत्प्रेषणं नाम तृतीयसर्गः अथ चतुर्थसर्गः सुग्रीव समीपगमनम् अथ प्रहृष्ट हनुमान् कृत्यवानिति तत्पथः श्रुत्वा मधुरभावं च सुग्रीवं मनसा गतः नालासर्गं चतुर्थसर्गः सुग्रीव समीपगमनम् अथ प्रहृष्ट हनुमान् कृत्यवानिति तत्पथः श्रुत्वा मधुरभावं च सुग्रीव मनसा गतः भव्य राज्यगमस्तस्य सुग्रीवस्य महात्मनः यदियं कृत्यवान् प्राप्तः कृत्यं चैदत् उपागतम् अथ परमसन्तुष्टः हनुमान् फलवर्षभः तद्दिवाच ततो वाक्यं रामं वाक्यविशारदः किमर्थं तं वनं घोरहं हम्बाघाननं मण्डितम् आगतसाङ्घ्य दुःखम नाणव्यालं मृगायुधम् अस्य तत्प्रसनं श्रुत्वा लक्ष्मणः रामचरितः आचक्ष्य महात्मानं रामं दशरथात्मजम् राजा दशरथनामः तिथिमान्
धर्मत्सरः चातुर्वर्ण्यं स्वधर्मेण नित्यमेव अप्यपालयत् तत्पेष्टो न पेष्टो विद्यते तस्य न च द्वेष्टित् कञ्चन स च सर्वेषु बोधेषु पितामह इवापरः अग्निष्टोमादिभिर्न इष्टावान् आप्ततक्षिणिः काश्यासं पूर्वजपुत्रः रामनाम जनेश्वरः शरण्य सर्वबोधानां पितुर्निर्देशपारगः वीरदशरथस्यायं पुत्राणां गुणवत्तमः राजलक्षणसम्पन्नः संयुक्तराजसम्पदा राजत्पृष्ठगणे वस्तम यथा साप्तं विहाकतः पायय च महातेज सीताया अनुगतो वशी दिनक्षय महातेज प्रभयेव दिवाकरः अहमस्यावरोह पादः गुणदास्यम् उपगतः कृतज्ञस्य भक्त्यस्य लक्ष्मणो नामधः सुतार्कस्य महार्कस्य सर्वभूतहितात्मनः ऐश्वर्यस्य हीनस्य वनवास आश्रितस्य च रक्षसा अवहृतवाद्यः रहिते कामरूपिणा कश्चिच्च ज्ञायते रक्षपत्नी येनास्य सा हृदा धनुर्नाम द्वितीयपुत्र सावत् राक्षसतां गतः आख्यातस्तेन सुग्रीवः समर्थबाणऋषभः स ज्ञास्यति महावीर्यस्तवपाद्य अपहारिणम् एवमुक्त्वा तनुस्वर्गं राजमाणो गतसुतं वेदत्य सर्वमाख्यातं यादातत्येन स्पृष्टः अहं चैव हि रामस्य सुग्रीवं शरणं गतौ यशत्वच्च विद्यानि आप्यतानुत्तमं यशः लोकनाथः पुरा वत्तः सुग्रीवं नादमिच्छति यथा तस्य पुरा ख्यासित् शरण्यो धर्मवत्सलः तस्य पुत्रः शरण्यश्च सुग्रीवं शरणं गतः सर्वलोकस्य धर्मज्ञः शरण्यशरणं पुरन्मेराघवः स्व अयं सुग्रीवं शरणं गतः तस्य प्रसादे प्रसेदेयुरिमा त्रिजः स रामः वाणरन्त्रस्य प्रसादम् अधिकाङ्क्षते येन सर्वगुणोपेदः प्रतिज्ञाम सर्वपार्थिवाः वाणिदा सततं राज्ञः सदा तर्षतेन त्वयि तस्यायं पूर्वजः पुत्रस्त्रिषु लोकेषु विश्रुतः सुग्रीवं वाणरन्त्रं तु राम शरणमागतः शोकाभिभूते रामेत्युः शोकार्तिः शरणं गते अर्थमर्हति सुग्रीवः प्रसादम् हरियूतपः एवं प्रमाणं संवित्ते करुणं साश्रुलोचनं हनुमान् प्रत्युवाचेदं वाक्यविशारदः कीदृशः बुद्धिसम्पन्नः जतक्रोध जितेन्द्रियः अष्टभ्यः वाणरन्त्रेण दृष्ट्यः दर्शनमागताः सखिराज्यात् प्रतिपृष्टः कृतवैरश्च बालिना कृतदारः वणे त्यक्तः प्राप्तः विलिकृतापुषं करिष्यति साहाय्यं युगयोत् भास्करात्मजः सुग्रीवसखचास्माभिः सीताया परिपार्गणे इत्येवमुक्त्वा हनुमान् श्लक्ष्णं मधुरया गिरा अभाषे साधु सगच्छेमः सुग्रीवमिति राघवम् एवं प्रमाणं धर्मत्वः हनुमन्तं स लक्ष्मणः प्रतिपूज्य यथा न्यायम् इदं प्रोवाच राघवम् कवि कथयते दृष्ट्वा यदायं वार्तात्मजः कृत्यवान् स अभिसम्प्राप्तः कृतकृत्यो असि राघव प्रसन्नमुखवर्णस्य व्यक्तं हृष्टस्य भाषते नान्तृतवक्षते धीरः हनुमान् मार्दात्मजः ततः महाप्राप्त्य हनुमान् मार्दात्मजः जगामादाय वीरः हरिराजाय राघवौ चक्षुरूपं परित्यज्य वानररूपमास्थितः पृष्ठमारोप्य तौ वीरौ जगाम कविकुञ्जरः तदु विपुलयशः कविप्रवीरः पवनसुतः कृतकृत्यवत् प्रहृष्टः गिरिवरमुरुविक्रमः प्रयादः सुशुभमदि सह रामलक्ष्मणाप्याम् इत्यस्य श्रीमद् रामायण वाल्मीकि आदिकाव्ये षड्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे सुग्रीवसमीपगमनं रामचतुर्थसर्गः श्री हरे नमः श्री हरे नमः जानिकान्तस्मरण जय जय राम राम அஞ்சாவது சர்க்கம் சுக்ரீவனுக்கும் ராமருக்கும் சக்கியம் ஏற்படுத்தி விடுறாரு ஹனுமான் குருநாதராக இருந்து ஜீவாத்மாவுக்கும் பரமாத்மாவுக்கும் லிங்க் பண்ணி விடுறது தான் குருனுடைய வேலை. அதை செய்து வைக்கிறாரு. பகவானை காமிச்சு கொடுத்ததும் சுக்ரீவனுக்கு ஆஞ்சநேயர் தான், அவரை கைப்பிடிச்சு வைக்கிறதும் ஆஞ்சநேயர் தான். ரொம்ப முக்கியமான கட்டம் இது, எல்லாரும் படிக்க வேண்டிய கட்டம், இதனால் கேட்க வேண்டிய கட்டம். இந்த கதையாக கேட்கணும், நிச்சயமாக ரொம்ப விசேஷம். இந்த கட்டமானது ரொம்ப விசேஷம். எல்லா மங்களமும் உண்டாகும் இந்த கதை கேட்டால், அவ்வளோ விசேஷம். இந்த கட்டத்துக்கு கேட்கறது ரொம்ப விசேஷம். பஞ்சாவது சர்க்கம் பஞ்சமசர்கः சுக்ரீவசக்கியம் ऋष्यमुखात्तु हनुमान् वत्पातं मलयं गिरिं
आचचक्षे तदा वीरहो कविराजाय राघवो अयम राम महाप्राप्तः संप्राप्तो திருடவிக்ரமः. ஆஞ்சநேயர் சந்திக்கிறதே ரொம்ப மங்களகரமான கட்டம். ஹனுமான் சந்திப்பதே நம்ம விசேஷமான கட்டம். அதையே நம்ம பாராயணம் பண்ணணும். இது சுக்ரீவ சக்கியம் வந்து ரொம்ப விசேஷம். இதையும் நம்ம கண்டிப்பாக பாராயணம் பண்ணணும். ஆஞ்சநேயர் வந்தாலே மங்களம் தான். இனிமேல்ட்டு ராமருக்கு துக்கமெல்லாம் குறைஞ்சிடும். ஆஞ்சநேயருடைய தரிசனத்தினால ராமருக்கே துக்கமானது குறைஞ்சி விடுகிறது. எல்லாருடைய துக்கமும் போயிட போகுது. இனிமேல் தான். பஞ்சம சர்க்கா சுக்ரீவ சக்கியம் ऋष्यमुखात् हनुमान गत्वात्तम मह्यम गिरिम आचक्ष तदा गिरिरहो कविराजाय राघवो अयम राम महाप्राप्यः संप्राप्तो दृढविक्रमः लक्ष्मणेन सह प्राप्तः रामो अयं सत्यविक्रमः इक्ष्वाकुणां कुले जातः रामो दशरथात्मजः धर्मे च निरतश्चैव पितुर्निर्देशकबालकः आजसूया अस्मिवेदश्च दक्षिणेनाभिदर्पितः दक्षिणश्च दयोत्सृष्टः गावः सदसहस्रशः तपसा सत्यवाक्येन वसुधायेन पाडितः श्रीहेदस्तस्य पुत्रो अयं राम अरण्यं समागतः अस्य वसतो अरण्ये नियतस्य महात्मनः रावणेन कृता भार्या सत्त्वं शरणमागतः भवता सख्यकामहुतौ सख्यकामहुतौ भ्रातरः रामलक्ष्मणौ प्रतिगृह्य अर्च्यवेदौ पूजनीयताम् उभौ दमावुभौ तत्र हनुमदो वाक्यम सुग्रीवो पृष्ठमानसः भयं सह राघवद्घोरं तजहौ विगतज्वरः सकृत्तमानुषं रूपं सुग्रीवः प्लवशभः दर्शनीयतमो बुद्धः प्रीत्या प्रोवाच राघवं भवान् धर्मविनीतस्य विक्रान्तः सर्ववत्सलः आख्यातः वायुपुत्रेण तत्पदो मे भवद्गुणाः तन्ममैवैष सत्कारो लाभश्चैवोत्तम प्रभोः यत्त्वमिच्छसि सौहार्दं पाणिनेन मया सह रोचते यदि वा शक्यम बाहुदेश प्रसादितः दुह्यतां पाणिर्मर्यादः बध्यतां ध्रुवा एतत् वचनं सत्तः सुग्रीवेण सुभाषितं स प्रहृष्टमणा हस्तं पीडयामास पाणिना सत्यम सहृतमारभ्य पर्यस्वजत पीडितं ततो हनुमान् सन्त्यज्य भिक्षुरूपमरिन्तमः काष्ठयो स्वेन जनयामास भावगं दीप्यमानं ततो वह्निं पुष्पराप्यच्च शत्रुदं वयोर्मध्ये अध सुप्रीदुः निदते सुसमाहितः ततो अग्निं दीप्यमानं तौ चक्रदुश्च प्रदक्षिणं सुग्रीवराघवश्चैव वयस्यत्वम् उपागतौ तद सुप्रीतमनसो तावुभौ हरिराघवौ अन्योन्यम अभिवीक्षन्तौ न तृप्तिम उपजग्मधुः अन्योन्यम अभिवीक्षन्तौ न तृप्तिम उपजग्मधुः तं वयस्क्यो अभिधि मे हृत्यो ह्येकं दुःखं सुखं च नौ तं वयस्क्यो असिमे हृत्यो ह्येकं दुःखं सुखं च नौ तं वयस्क्यो असिमे हृत्यो ह्येकं दुःखं सुखं च नौ सुग्रीव राघव वाक्यम इत्युवाच प्रहृष्टवत् तदस कर्ण बहुलाम चित्तः शाखां सुपुष्पितां सालस्य अस्तेभ्यः सुग्रीवो विशसाद रसराघवः लक्ष्मणायावत् संहृष्टः हनुमान् प्रवगर्षभः शाखां चन्दनवृक्षस्य तदोः परमपुष्पितां अथ प्रहृष्ट सुग्रीवः सक्षतं मदर्या गिरा तद्युवाच तदा राम हर्षाव्याकुललोचनः अहं विने कृतो नाम सरामीह भयात्युतः तदभाग्य वनेत्रस्तः दुर्गमेदुपाश्रितः स्वहं त्रस्तः वनेर्भीतः असाम्य उत्क्रान्तचेतनः वालिना कृत प्रातः कृतवैरश्च राघव वालिनो मे महाभाग भयार्तस्याभियं गुरुः कर्तुमर्हसि काकुत्स्थ भयं मे न भवेत् यदा एवमुक्तस्तु तेजस्वी धर्मश्च धर्मवत्सलः सत्यभाषत काकुत्स्थः सुग्रीवं प्रहसन्निव अपकारफलमवित्रं विदितं मे महाकवे वारिणं तं वदिष्यामि दपभार्या अपहारिणम् अमोघः सूर्यसङ्कासा ममैदे निशिता सरः तस्मिन् वारिणिः दुर्दृष्टेः निवदिष्यन्ति वेगिताः अंगवत्र प्रदिच्छन्नः महेन्द्र शनिसन्निपाः दीक्षः रुचिपर्वाणः सरोषा
भुजगा इव सामर्थ्यपालिनं पश्यः क्रूरैरासि विशोभमैः करैर्विनिहतं भूमः विशीर्णमिव पर्वतं तदुत तत्वचनं सत्त्वः राघवस्यात्मनो हिदं सुग्रीव परमप्रीतः सुमहत् वाक्यमब्रवीत् तव प्रसादेन नृसिंह राघव प्रियां च राज्यं च समप्रियामहं तदा गुरुत्वं नरदेव वैरिणं यदा न हिंस्यात् स पुनर्ममाक्रजम् सीता कवीन्द्रक्षणदाचराणां राजीव हेम ज्वलनोपमानि सुग्रीव राम प्रणय प्रसंगे वामानि नेत्राणि समं स्फुरन्ति सीता कवीन्द्र क्षणदाचराणां राजीव हेम ज्वलनोपमानि सुग्रीव राम प्रणय प्रसंगे वामानि नेत्राणि समं स्फुरन्ति सीता कवीन्द्र क्षणदाचराणां राजीव हेम ज्वलनोपमानि सुग्रीव राम प्रणय प्रसंगे वामानि नेत्राणि समं स्फुरन्ति इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे सुग्रीव सख्यं नाम पंचम सर्गः। श्री हरे नमः श्री हरे नमः श्री हरे नमः जानिकान्तस्मरणं जय जय राम राम। षष्ठ सर्गः वृषण प्रत्या अभिज्ञानं पुनरेव अप्रवित्प्रेतः सुग्रीवः रघुनन्दनम् अयमाख्यादि मे रामः सचिवो मन्त्रिसत्तमः। श्री हरे नमः श्री हरे नमः श्री हरे नमः जानिकान्तस्मरणं जय जय राम राम। அதாவது ராமரும் சுக்ரீவனும் கை கோர்த்தது அந்த சுபசகுனத்தில் வந்து சீதைக்கு சுபசகுனம், ராமருக்கு சுபசகுனம், வாலிக்கும் ராவணனுக்கும் அசுப குணங்கள் ஏற்படுதான். சீதைக்கு சுபசகுனம் ஏற்படுதான், ராமருக்கு சுபசகுனம் ஏற்படுதான், சுக்ரீவனுக்கும் சுபசகுனம் தான் ஏற்படுது. ரொம்ப விசேஷம். அதாவது இடதுபுறம் கண்ணு துடிச்சதுன்னா பெண்களுக்கு மங்களம், ஆண்களுக்கு அது அமங்கலம். ராவணனுக்கும் இடது தோளும் இடது கண்ணும் ராவணனுக்கும் வாலிக்கும் துடிக்கிறது, அதனால் அவனுக்கு அமங்கலம். சீதைக்கு வந்து சுக்ரீவன்லாம் வந்து பார்த்தா இல்லை, சீதைக்கு வந்து இடது பக்கம்தான் துடிக்குது அப்படின்னா அவளுக்கு மங்களம் ஏற்பட போகுது அப்படின்னு அர்த்தம். சுக்ரீவனும் ராமனும் சக்கியம் பண்ணது அந்த காலமானது மங்களகரமான காலம். சரி, இத்தோட இன்னைக்கு பூர்த்திக்கணுமோ. அடுத்தது வந்து ஆறாவது சர்க்கம் அடுத்த பகுதியில் பார்க்கலாம். ஸ்ரீ ஹரே நம ஸ்ரீ ஹரே நம ஸ்ரீ ஹரே நம ஜானகி காந்தஸ்மரணம் ஜெய ஜெய ராம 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 ராம் ராம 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 ராம் ராம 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 ராம். राम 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 सस्य प्रजाप्त्या परिवाले अन्तां न्यायेन मार्गेण महिमैषः को ब्राह्मणेभ्य सोमस्तु नित्यं लोकाः समस्ता सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायण यदि समर्पयामि। श्रीरामर्पणमस्तु। जय जानकीकान्तस्मरणं जय जय राम राम। गोपिका जीवनस्मरणं गोविंद गोविंद। हर हर नम पार्वती पदये हर हर महादेवा। सिद्धिविनायक स्वामी की जय, आंजनेय स्वामी की जय, सद्गुरु महाराज की जय, सकल साधु मंडली की जय। राम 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 राम।